श्रीकामः सततं जपे श्री सुक्त आवर्तन तिसरे हिरण्यवर्णां हरिणी सुवर्णरजतस्रजां चन्द्रा हिरण्मयी लक्ष्मी जातवेदोम आवह ताम् आ आव। जातवेदो लक्ष्मी मनपगामिनी यस्यां हिरण्यविन्देयं गामश्वं पुरुषानहम् अश्वपूर्वाव्रतमध्या अस्ति नादप्रभोदिनी श्रियं देवीमुपवये श्रीर्मादेवी ऋषताम् स्मितां हिरण्यप्राकारा आद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे सितां पद्मवर्णा कामिहोप्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्ती श्रियं लोके देवजुष्ठामुदारा तां पद्मिनी शरणं प्रपद्ये अलक्ष्मीर् मे दशतां त्वां वृणे आदित्यवर्णे तपसो धिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देव सखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे शुत्पिपासां ज्येष्ठाम् ज्येष्ठां अलक्ष्मीर्नाशयाम्यहम् अभूरिमसमृद्धिं च सर्वां निर्णुद मे गृहा गन्धद्वारां दुराधर्षां नित्यपुष्टां करिषिणीम् ईश्वरीव सर्वभूतानां रामीहोप्वये श्रियं मनसः काममाकूतिं वाचः सत्यमश्रीमही पशूनारूपमन्यस्य मयि श्रीश्रयताव्यशः कर्दमेन प्रजाभूता मयि सम्भव श्रियं वासय मे कुले मातरं पद्ममालिनी आपसृजन्तु स्निग्धानि चिक्लीतवसमे तव स मे गृहे निचदेवी मातरं श्रियं वासय मे कुले आद्रां पुष्करिणीं पुष्टि पिङ्गलां पद्ममालिनी चन्द्रां हिरण्मयीं लक्ष्मी जातवेदोम् आवह आद्रा व्यकरिणीव्यष्टीं सुवर्णां हेममालिनीं सूर्यां हिरण्मयी लक्ष्मी जातवेदोम आवह ताम् आवह जातवेदो लक्ष्मी मनपगामिनी यस्यां हिरण्यं प्रभूतम् गावो दास्योऽश्वान् विन्देयं पुरुषानहं यशुचिप्रयतो भूत्वा जुहुयादाजमन्वहं सुक्तं पञ्चदशर्चं च श्रीकामः सततं जपे ओ हिरण्यवर्णावर्णि वर्णरजतस्रजा चन्द्रां हिरण्मयी लक्ष्मी आवह ताम आवह जातवेदो लक्ष्मी मनपगामिनी यस्यां हिरण्यविन्देयं गामश्वं पुरुषानहम् श्वपूर्वारवध्या हस्तिनादप्रबोधिनी श्रियं देवीमुपवये श्रीर्मादेवी जुषतां कां सोस्मितां हिरण्यप्राकाराम् आद्रां ज्वलन्तीं तृप्तान् तर्पयन्ती पद्मे स्थितां पद्मवर्णां तामिहो पव्वये श्रियं चंद्रां प्रभासां यशसा ज्वलन्ति श्रियं लोके देवजुष्टाम् उदाराम् तां पद्मिनीमिव शरणमहं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां रुणे आदित्यवर्णे तपसो दिजातो वनस्पतिस्तव वृक्षोऽल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाया अलक्ष्मीः उपैतु मां देवसकः कीर्तिश्च मणिनाशः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे श्रुत्पिपासामलां ज्येष्ठां अलक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वा निर्णुदमे गृहात् गन्धद्वारां दुराधर्षां नित्यपृष्ठां करीषिणीं ईश्वरी सर्वभूतानाम् तामिहोप्वये श्रियं मनसः काममाकूतिं वाचः सत्यम श्रीमही पशूनारूपमन्नस्य मै श्रीशयतायशः कर्दमेन प्रजाभूताम मै संभव कर्दम श्रियं वासयमे कुले मातरं पद्ममालिनी आपसृजन्तु स्निग्धानि शिक्ली गृहे निच देवी मातरं श्रियं वासय मे कुले आद्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मी जातवेदो मावः आद्रां यकरिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीलक्ष्मी जातवेदोमावह ताम् आवह जातवेदो लक्ष्मी मनपगामिनी यस्यां हिरण्यं प्रभूतम् गावो दास्योऽस्वान् विन्देयं पुरुषानहं यश्चुचि प्रयतो भूत्वा जुहुया राजमन्वहं सूक्तं पञ्चदशर्चं च श्रीकामः सततं जपे श्रीसूक्त आवर्तन दुसरे ओ, ओ। िरण्यवर्णा हरिणी सुवर्णरजतस्रजा चन्द्रां हिरण्ययी लक्ष्मी मावह, काम आवह ताम् आवह जातवेदो लक्ष्मी मनपगामिनी यस्यां हिरण्यविन्देयम् कामश्वं पुरुषानहम् अश्वपूर्वाव्रतमध्या हस्तिनादप्रबोधिनी नादप्रबोधिनीं श्रियं देवीमुपवये श्रीर्मा देवी जुषतां कां सोस्मितां हिरण्यप्राकाराम् आद्रां ज्वलन्तीं तृप्तां तर्पयन्तीम् पद्मे स्थितां पद्मवर्णा रामिहोप्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्ती श्रियं लोके देवजिष्टामुदारां तां पद्मिनीमीं शरणाहं अलक्ष्मीर्मे नश्यतां त्वां ऋणे आदित्यवर्णे तपसो दिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च भार्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिनाशः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे श्रुत्पिपासामलां ज्येष्ठां अलक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वा निर्णुदमे मे गृहात् गन्धद्वारां दुराधर्शां नित्यपृष्ठां करीषिणीं ईश्वरीव सर्वभूतानाम् मिहोपव्यये श्रियं मनसः काममाकूतिं वाचः सत्यं श्रीमही पशूनारूपमन्यस्य मयि श्रीशयतां यशः कर्दमेन प्रजाभूता मयि सम्भव श्रियं वासय मे कुले मातरं पद्ममालिनी आपसृजन्तुसिग्धानी चिकली चिक्लीतवसमे गृहे मे देवी मातरं श्रियं वासय मे कुले आद्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनी चन्द्रा हिरण्मयीं लक्ष्मी आवह आरां यकरिणीव्यष्टि सुवर्णां हेममालिनी सूर्यां हिरण्मयी लक्ष्मी जातवेदोम ताम आवह ताम् आवह जातवेदो लक्ष्मी मनपगामिनी यस्यां हिरण्यं प्रभुतं गावो दास्योऽवान् विन्देयं पुरुषानहं यशुचिप्रयतो भूत्वा जुहुयादाजमन्वहं सुक्तं पञ्चदश श्रीकामः सततं जपेत् श्रीसूक्त आवर्तन तिस्रे ओ हिरण्यवर्णा हरिणी सुवर्ण चन्द्रां हिरण्मयीं लक्ष्मी जातवेदोमावह जातवेदोम आवह जातवेदो लक्ष्मी मनपगामिनी यस्यां हिरण्यविन्देयं गामश्वं पुरुषानहम् अश्वपूर्वाव्रतमध्या अस्ति नादप्रबोधिनीं श्रियं देवीमुपवये श्रीर्मादेवीशतां कां सोस्मितां हिरण्यप्राकारा आद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मेसितां पद्मवर्णा तामि हो पव्वए श्रीयम् चंद्राम प्रभासाम यशसा ज्वलंती श्रीयम् लोके देवजुष्टामुदारां ताम पद्मिनीमी शरणम अहं प्रपद्ये अलक्ष्मीर्मे नशतां त्वं गृणे आदित्यवर्णे तपसोदिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च भार्या अलक्ष्मीः उपैतु मां देवसकः कीर्तिश्च मणिनाशः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे शुत्पिपासां ज्येष्ठाम् अलक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निर्णुदमे गृहा गन्धद्वारां दुराधर्षां नित्यपुष्टां करिषिणीं ईश्वरीव सर्वभूतानां तामिहोप्वये श्रियं मनसः काममाकूतिं वाचः सत्यमशीमही पशूनारूपमन्यस्य मयि श्रीशयताव्यशः